विजयोस्तु सरस्वती वाग्विभवे गणचन्दन कुङ्कुमलिप्तकुचस्तबकालसतन्विजगद्विनुते नवशारदनीरदरं यतनो विजयोस्तु सदा जय भारति ते परमेष्ठिरजो गुणरम्य सुखास्वदरागरसोदय रूपिणि मां करुणायतलोचनि वाग्विभवे परिपाहि सरस्वती विश्वनुते शरदिन्दु मृदुस्मितमञ्जुलसद्रुचिराभरबिम्बफले ललिते परिपूर्णसुधांशु मुखाम्बुरुहे प्रणमाम्यहमीश्वरि पालय मां निगमान्तवनान्तरचारुणि सुगुणाश्रयवाङ्मयरूपिणि मां त्रिजगन्नुत सद्गुणसाधुमते भुवनेश्वरि पालय नौमिः ते ललितद्युति निर्जितचारु जगद्विभवे गुणसुन्दरि साधुमते कलरम्य विशिष्ट सुशब्दनिधे परमेश्वरि भारति पाहि शिवे ललितं हृदयं वचनं मधुरं नयनैयुगलं करुणाब्धिमयं मृदुलौ सुभगौ नवपद्मनिभौ परिदर्शय मे तव सच्चरणौ। महासरस्वत्यै नमः। प्रार्थना पूर्वक పుష్పాక్షతాం సమర్పయామి। రెండు చేతులతో కలశం పైన అమ్మవారి పైన పూలు అక్షతలు వేసుకొని నమస్కారం చేసుకోండి। పుష్పాక్షతాం సమర్పయామి।